ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः नैष्ठिकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् दिवसे नाम भाद्रपदमासे शुक्लपक्षे ऋषिपञ्चम्यां बुधवासरे एतदनुसारं सेप्टेम्बर् मासस्य 20तमे दिनाङ्के 23 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकम् अस्माकं समेषां मङ्गलं भवेत् तदर्थं वयं सद्ग्रन्थं सेवयामः। सर्ववेदान्त सिद्धान्त गोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि अत्र अस्माभिः इदमेकं रूपकं ज्ञातं यत् एकः घटः अस्ति, तस्मिन् घटे जलमस्ति, जले सूर्यस्य प्रतिबिम्बम् अस्ति, प्रतिबिम्बे स्थितः सूर्यः एव वास्तविकः सूर्यः अस्ति इति ज्ञानं नास्ति। तद्वत् आत्मनः तावत् कालपर्यन्तं प्रतीतिः न भवति। घटोदके बिम्बितमर्कबिम्बमालोक्य मूढो रविमेव मन्यते तथा चिदाभासमुपाधिसंस्थं भ्रान्त्याहमित्येव जडोऽभिमन्यते। तर्हि कः मूढः कः जडः? तर्हि जलाशये स्थितस्य सूर्यस्य प्रतिबिम्बं दृष्ट्वा प्रतिबिम्बे एव सूर्यः वास्तविकः अस्ति एतादृशं ज्ञानं यस्मिन् वर्तते सः जडः अस्ति, सः मूढः अस्ति। एतदस्माभिः ज्ञातम्। इतः परमग्रे भगवत्पादाः कथयन्ति घटं जलं तद्गतमर्कबिम्बं विहाय सर्वं विनिरीक्ष्यतेऽर्कः तटस्थ एतत्त्रितयावभासकः स्वयं प्रकाशो विदुषा यथा तथा। एवं प्रकारेण अयं श्लोकः अस्ति। आदौ एतस्य श्लोकस्य अस्माभिः पदच्छेदः क्रियते। घटं जलं तद्गतम् अर्कबिम्बं विहाय सर्वं विनिरीक्ष्यते अर्कः एतत् त्रितयावभासकः स्वयं प्रकाशः विदुषा यथा तथा। एवं प्रकारेण एतस्य श्लोकस्य आदौ पदच्छेदः भवति। सर्वादौ अस्माभिः सरलार्थरूपेण यदि किञ्चित् ज्ञेयमस्ति चेत् बुद्धिमान् पुरुषः
कः बुद्धिमान् पुरुषः? तर्हि घटः, घटे स्थितं जलम्, एवं च तस्मिन् पतितं प्रतिबिम्बम्, एतत् सर्वं त्यक्त्वा केवलं वास्तविकं स्वयं प्रकाशितं सूर्यं पश्यति स एव विद्वान्। किन्तु आकाशे स्थितः सूर्यः एव घटं जलं प्रतिबिम्बं च प्रकाशयति। एतादृशं ज्ञानं यस्मिन् वर्तते तद् ज्ञानमेव वास्तविकं ज्ञानमस्ति, तद् ज्ञानं यथार्थ ज्ञानमस्ति, तद् ज्ञानं तटस्थ ज्ञानमस्ति इति अत्र भगवत्पादाः कथयन्ति। इदानीं किञ्चित् विस्तृततया एतस्य श्लोकस्य वयं चर्वणां कुर्मः। किं कथयति? तर्हि घटे जलमस्ति, जले सूर्यस्य प्रतिबिम्बमस्ति, किन्तु प्रतिबिम्बस्य पूर्णः परिचयः नास्ति इति कृत्वा स एव सूर्यः अस्ति इति कश्चित् विचारयति, किन्तु यः विचारयति सः मूढः अस्ति, सः जडः अस्ति। तर्हि यावत् कालपर्यन्तम् एतत् त्रितयम् अस्ति, एतत् त्रितयं नाम एतत्त्रयम्, एतत्त्रयं नाम घटः, घटे स्थितं जलम्, एवं च जले स्थितं प्रतिबिम्बम्, एतत्त्रयम्, तावत् कालपर्यन्तम् ध्यानस्य प्रतिबिम्बं भवितुं नार्हति। वास्तविकः सूर्यः कः? एतद् ज्ञानं यावद् नास्ति, यावद् एतत्त्रयम् अवलोक्यते तावत् तत् तटस्थ ज्ञानं नास्ति। यथा महाभारते प्रसिद्धः प्रसङ्गः, गुरुद्रोणाचार्येण सर्वेपि शिष्याः पृष्टाः, इदानीं लक्ष्यवेधं कर्तव्यमस्ति, सर्वेपि बाणानुसन्धानं कुर्वन्तु। सर्वैः बाणानुसन्धानं कृतम्, एकं लक्ष्यं गुरुणा दत्तमासीत्, प्रसिद्धोऽयं प्रसङ्गः। तथापि अत्र सिद्धं कर्तुं, प्रसङ्गमिमं सिद्धं कर्तुं तं प्रसङ्गं स्मरामि। केनचिदुक्तं वृक्षः अस्ति, वृक्षस्य शाखा अस्ति, शाखायां खगः अस्ति, खगस्य नेत्रमिव किमपि प्रतीयते इति केनचिदेकेन छात्रेण, केनचिदेकेन शिष्येण एतादृशम् उक्तं, कथितं। सर्वैः तत्तत्पद्धत्या उक्तं, किन्तु पश्चात् पार्थः, अर्जुनः, गुडाकेशः, एकः भारतः अस्ति, कौन्तेयः अस्ति, सः कथयति, अहं नेत्रसदृशं किमपि प्रतीयते तद् एकं विहाय अन्यत् किमपि न पश्यामि। तर्हि साक्षात् लक्ष्यमेव साधितं, नाम यद् द्रष्टव्यमासीत् तदेव दृष्टम् इति अत्र पुनः अनुसन्धानं कर्तव्यमस्ति। यावत् चेतसि भावः अस्ति, यावद् मनसि भावः अस्ति यत् अयं घटः अस्ति, एतस्मिन् घटे जलमस्ति, जले सूर्यस्य प्रतिबिम्बमस्ति, एवं च एतत् प्रतिबिम्बं नास्ति, अपि तु अयमेव सूर्यः अस्ति, एवं प्रकारेण अत्र उक्तमस्ति। तर्हि वास्तविकः सूर्यः कः इति दृग्गोचरः भवति। जले सूर्यस्य यत् प्रतिबिम्बम् अस्ति तत् प्रतिबिम्बमेव वास्तविकं यदि लगति चेत् ब्रह्मांडे संपूर्णं जगत् प्रकाशयति सः सूर्यः दृग्गोचरः न भवति, तत्र दृष्टिः न गच्छति। अस्माकं तु अवस्था, दशा, स्थितिः तादृशी वर्तते, तस्मिन्नेव क्षेत्रे वयं स्मः इति कृत्वा एतादृशाः बहवः प्रसङ्गाः श्रुताः स्युः। अतः आकाशे स्थितस्य सूर्यस्य अवलोकनम् अस्माभिः अर्घ्यमाध्यमेन बहुधा क्रियते। अतः अत्र प्रतिबिम्बस्य भावः स्थूलदृष्ट्या न अपि तु सूक्ष्मदृष्ट्या अस्माभिः स्वीकर्तव्यः वर्तते। एतस्मिन् प्रसङ्गे, एतस्मिन् उदाहरणे अपि स्थूलदृष्टेः आवश्यकता नास्ति, सूक्ष्मदृष्टेः आवश्यकता अस्ति। तर्हि प्रश्नः भवति, अत्र सूक्ष्मदृष्टिः का वर्तते? तर्हि आकाशे यः स्थितः सूर्यः अस्ति सः सूर्यः घटं विना, जलं विना, प्रतिबिम्बं विना अपि सः सूर्यः एव अस्ति। किन्तु अत्र प्रतिबिम्बे यः सूर्यः अस्ति सः सूर्यः तावत् कालपर्यन्तमेव सूर्यः अस्ति यावत् कालपर्यन्तं घटः अस्ति, घटे जलमस्ति, जले प्रतिबिम्बम् अस्ति।
इदं कथनम् इदं तात्पर्यम् अस्माभिः एकं स्वीकर्तव्यमस्ति। किन्तु आकाशे स्थितः सूर्यः घटरहितः जलरहितः प्रतिबिम्बरहितः अस्ति इति कृत्वा सः वास्तविकः सूर्यः अस्ति, मूलरूपेण सूर्यः अस्ति, सूर्यः स्वस्वरूपे अस्ति, स्वस्वरूपे इति अत्र अस्माभिः इदमेकं ज्ञेयम्। एतावद् यदि अस्माभिः ज्ञातं यत् घटः अस्माभिः ज्ञातः, जलम् अस्माभिः ज्ञातं, तत्र प्रतिबिम्बमपि अस्माभिः ज्ञातं, किन्तु एतेषां सर्वेषां प्रकाशकः एकः सूर्यः अस्ति। तत्र स्थितं प्रतिबिम्बं दृष्ट्वा अस्माभिः जलस्य परिचयः न प्राप्यते, घटस्य परिचयः न प्राप्यते, अपि तु घटः अस्ति, घटे जलमस्ति इति कृत्वा जले प्रतिबिम्बं दृश्यते। कदाचित् तथा लगति किमिदं चलति, घटः जलं प्रतिबिम्बम् आकाशे स्थितः सूर्यः तटस्थलक्षणम् इदं किम् अस्ति? किन्तु भगवत्पादाः कोऽयमात्मा तत्सिद्धं कर्तुम् एतत् वर्णयन्ति। तर्हि एतादृशस्य प्रसङ्गस्य सम्यक् प्रकारेण समाराधनं कृत्वा कोऽयमात्मा इति ज्ञातुं शक्यते। तर्हि घटः अस्ति, जलमस्ति, प्रतिबिम्बमस्ति, त्रयाणामपि प्रकाशकः कश्चित् सूर्यः भिन्नः अस्ति। स च सूर्यः आकाशे अस्ति। जले यत् सूर्यस्य प्रतिबिम्बं पतति तेन प्रतिबिम्बेन जलं प्रकाशितं न भवति, घटः प्रकाशितः न भवति, अपि तु वास्तविक सूर्येण घटः प्रकाशितः अस्ति, जलं प्रकाशितम् अस्ति, एवं च सूर्यः प्रकाशितः वर्तते। अत्र प्रश्नः भवति, कीदृशः प्रश्नः भवति? प्रातः काले यदि इयं चर्चा चलति चेत् सूर्यस्य उदाहरणं दातुं शक्यते, किन्तु रात्रौ यदि चर्चा चलति तर्हि घटः अपि भवतु, जलमपि भवतु, किन्तु सूर्यस्य स्थाने चन्द्रः भवतु। एतादृशः भावः कदाचित् कस्यचित् मनसि समुद्भूतः इति मया अनुभूतम्। यत् इदानीं रात्रिकालः अस्ति, इदानीं सूर्यः नास्ति, तर्हि चन्द्रस्य उदाहरणं दत्वापि प्रसङ्गोऽयं साधयितुं शक्यते, साधयितुं न शक्यते। भगवत्पादैः सूर्यः उक्तः चेत् सूर्यः एव एकम्। द्वितीयम् एतस्य यत् कारणमस्ति तत् कालक्रमेण वच्मि। भगवत्पादैः चन्द्रः स्वीकृतः चेत् अस्माभिः चन्द्रः स्वीकर्तव्यः। महापुरुषाणां वचनेषु चञ्चुपातः न कर्तव्यः। वयं न जानीमः भगवत्पादैः यदा अयं श्लोकः उच्चारितः, पाठितः, शिक्षितः, बोधितः, उदाहृतः, तस्मिन् समये दिवसः आसीत् वा रात्रि? सूर्यस्य उदाहरणं तदर्थं दत्तं, दिवसे अयं प्रसङ्गः आगतः आसीत् इति कृत्वा कदाचित् रात्रि स्यात्, किन्तु तथापि उदाहरणं सूर्यस्यैव दत्तं स्यात्। किन्तु चन्द्रस्यापि उदाहरणं स्पष्टं भवति, किन्तु तत् तटस्थं न भवति। कया रीत्या तटस्थं न भवति तदानीं ज्ञातुं शक्यते यदा सावधानतया श्रूयते। यदि वयं सावधानेन शृण्मः चेदेव भवन्तः अग्रे गत्वा वक्ष्यन्ति यत् भवतु रात्रिकालः अस्ति, तथापि अत्र सूर्यस्यैव उदाहरणं देयं भवति, न तु चन्द्रमसः। नान्यथा रात्रिकालः अस्ति, घटः अस्ति, घटे जलम् अस्ति, आकाशे चन्द्रः अस्ति, चन्द्रस्य प्रतिबिम्बं तत्र पतति जले, एवं च तेन प्रतिबिम्बेनापि इदं कथनं साधयितुं सिद्धं कर्तुं च शक्यते, किन्तु तथा नास्ति, तथा न भवति, तथा न कर्तव्यम्। महापुरुषाणां वचनेषु विक्षेपः न कर्तव्यः। तेषां कथनं बहु दीर्घतमं कथनं भवति, अस्माकं दृष्टिः तत्र न गच्छति। वयं तु अल्पज्ञाः इति कृत्वा अस्माकं मनसि चेतस्सु मनस्सु कदाचित् एतादृशः विचारः आगच्छेत् यद् देशकालधर्मानुसारं उदाहरणं स्वीकर्तव्यं भवति, किन्तु तथा नास्ति। सूर्यः स्वयं प्रकाशितः अस्ति, तर्हि पुनः अत्र पक्षः प्रतिपक्षः आगच्छति। चन्द्रमाः अपि स्वयं प्रकाशितः वर्तते।
वास्तविक रूपेण मूलं गच्छामः चेत् पुनरेकवारम् अहं कापिलेयोपाख्यानं स्मरामि। कापिलेयोपाख्यानं नाम कपिलगीता। कपिलगीता नाम भगवान् कपिलः स्वमात्रे देवहूत्यै उपदेशं ददाति। तस्मिन् समये भगवान् वदति सांख्यशास्त्रस्य उपदेशावसरे, योगशास्त्रस्य उपदेशावसरे, मद्भयाद् वाति वातोऽयं सूर्यस्तपति मद्भयात् वर्षतेन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात्। एतादृशः प्रसिद्धः श्लोकः अस्ति। तत्र आगतमस्ति सूर्यः तपति मद्भयात्। इदमेव कथनं पुनः श्रीमद्भगवद्गीतायां 15 अध्याये वर्तते। यदादित्यगतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। तर्हि सूर्ये चन्द्रमसि अग्नौ यत्तेजः अस्ति तत्तेजः परमात्मनः वर्तते इति भगवद्गीता प्रमाणम्। तत्र च भागवत प्रमाणम्। तर्हि अत्र भगवत्पादः पुनः सूर्यस्य प्रतिबिम्ब विषये किमर्थं चर्चां विदधति, तस्यापि कारणं वर्तते। कालक्रमेण वयं तत्र ज्ञातुं प्रवृत्ताः भवामः। तर्हि अत्र उक्तं किमुक्तं? घटः अस्ति, जलम् अस्ति, प्रतिबिम्बम् अस्ति, किन्तु एतेषां सर्वेषां प्रकाशकः कश्चिदन्यः अस्ति। वा सूर्यः कुत्रचित् अन्यत्र अस्ति। यस्य सूर्यस्य कृपा प्रसादेन वयं तद् वक्तुं शक्नुमः यद् अयं घटः, एतस्मिन् घटे इदं जलम्, एवं च एतस्मिन् जले इदं प्रतिबिम्बम् इति वक्तुं प्रभवामः। तावत् पूर्णं न भवति। ततोप्यग्रे किमस्ति? तर्हि सूर्यः स्वयं प्रकाशितः वर्तते। अध्यात्ममार्गे पुराण परंपरायां, वेद परंपरायां कदाचित् तथा वक्तुं प्रभवामः यत् सूर्यः स्वयं प्रकाशितः नास्ति, सूर्येणापि प्रकाशः कुतश्चित् स्वीकृतः वर्तते, कुतश्चित् स्वीकृतः अस्ति। तर्हि अत्र प्रश्नः भवति, सूर्यः प्रकाशितः एव अस्ति, स्वयं प्रकाशितः अस्ति, सूर्ये स्वस्य प्रकाशः अस्ति, एवं च तेन एकेन सूर्येण सर्वाण्यपि वस्तूनि प्रकाशितानि भवन्ति। एतस्य एकः अर्थः भवति चन्द्रमसा सर्वं प्रकाशितं न भवति, अपि तु सूर्येण सर्वं प्रकाशितं भवति इति कृत्वा भगवत्पादे कदाचिदत्र सूर्यः स्थापितः। पुनश्च द्वितीयं कारणं, चन्द्रमसि अमावास्या वर्तते, चन्द्रमसि वृद्धिक्षयत्वम् अस्ति इति कृत्वा यदा क्षयः भवति, यदा कृष्णपक्षः भवति, यदा प्रतिपत्तिथौ चन्द्रमाः भवति चेत् तस्मिन् समये तादृशः प्रकाशः नास्ति, यादृशः प्रकाशः पूर्णिमायाम् अस्ति इति कृत्वा भगवत्पादेन कदाचिदत्र सूर्यः एव स्थापितः स्यात्। इदमपि अन्तिमं परमं चरमं कारणं नास्ति। अत्र ये विचाराः समुत्पन्नाः भवन्ति एतयोर्द्वयोर्मध्ये नाम सूर्यचन्द्रयोः मध्ये। किन्तु यः विद्वान् अस्ति, पूर्वस्मिन् श्लोके अस्माभिः ज्ञातं कः मूर्खः, कः जडः, कः मूढः, तदस्माभिः ज्ञातम्। इदानीम् अनेन द्वितीयेन श्लोकेन तद्कथनं पूर्णतया सिद्धं भवति। तद्कथनं नाम यथा पूर्वस्मिन् श्लोके जड़ विषये, मूढ़ विषये, मूर्ख विषये उक्तं, तद्वत् यदि कश्चित् विद्वान् अस्ति, यदि कश्चित् ज्ञाता अस्ति, यदि कश्चित् उपासकः अस्ति चेत् सः कया रीत्या एतस्य प्रसंगस्य दर्शनं कर्तुं शक्नोति चेदत्र उक्तमस्ति, स एव विद्वान्, यः विद्वान् आत्मविद् भवति। आत्मविद् भवति, आत्मानं जानाति स विद्वान् इति एका व्याख्या वर्तते। विद्वान् इति शब्दस्य एका व्याख्या इयं वर्तते। आत्मानं जानाति, आत्मवित्, आत्मानं वेत्ति, आत्मवित्। आत्मज्ञः, सर्वज्ञः, अल्पज्ञः, प्राज्ञः, अज्ञः, बहवः शब्दाः सन्ति। येषु शब्देषु पृष्ठे ज्ञ आगच्छति। ज्ञ, ज्ञाता, बुद्धा, एतत्। तर्हि अत्र
यः पुरुषः आत्मनः ज्ञानं प्राप्नोति सः पुरुषः एव विद्वान् अस्ति। विज्ञाने इति धातुः वर्तते। तर्हि अत्र विज्ञाने इत्यत्र ज्ञानं प्राप्तव्यमस्ति वा ज्ञेयमस्ति? तर्हि किं ज्ञेयमस्ति? तर्हि उपनिषत्सु उक्तं वर्तते, आत्मा वा अरे द्रष्टव्यः श्रोतव्यः मंतव्यो निदिध्यासितव्यः। आत्मानं विद्धि, आत्मानं विद्धि इत्यत्रापि विज्ञाने धातोः अत्र उक्तं वर्तते। अतः यः आत्मतत्त्वं जानाति सः विद्वान्। अत्र विज्ञाने अर्थात ज्ञानमस्ति, अर्थात जानाति, तर्हि यः जानाति सः विद्वान्, यः जानाति सः विद्वान्। किन्तु किं जानाति एतदपि स्पष्टं कृतमस्ति, आत्मानं जानाति चेदेव विद्वान्। आत्मवित् स आत्मवित् तरति, स तरति लोकान्, एतदपि अस्ति तत्र ईशावास्योपनिषदि। स तरति, यः तरति सः तारयति। तर्हि अत्र उक्तम् आत्मनः ज्ञानं यस्मिन् वर्तते स एव विद्वान् अस्ति। तर्हि इदानीं यस्य प्रसंगस्य अस्माभिः चर्चा कृता, एतस्य प्रसंगस्य एतस्य रूपकस्य तात्पर्यं किं तदिदानीम् आगच्छति। सावधानेन शृण्मः। पुराणानाम् इदं वचनं वर्तते, सावधानतया शृणु। तर्हि अत्र इदं कथनमस्ति। किं कथनमस्ति? घटः एकः अस्ति, घटे जलम् अस्ति, जले प्रतिबिम्बम् अस्ति। तर्हि अत्र रूपकत्वेन अस्माभिः किं स्वीकर्तव्यमस्ति इति इदानीं वयं ध्यानेन शृण्मः। घटः नाम शरीरम्, घटः नाम शरीरम्, जलं नाम विचाराः, तरंगाः, कल्पनाः इति जलम्। एवं च प्रतिबिम्बं नाम जीवः। तावत् काल पर्यन्तं जीव संज्ञा अस्ति, यावत् काल पर्यन्तं प्रतिबिम्बे सूर्यभावः, सूर्यस्य भावः अस्ति, तावत् काल पर्यन्तं जीव संज्ञा अस्ति। परिमाणं तस्य दत्तं वर्तते श्वेताश्वेतरोपनिषदि, तत्र न गच्छामः। किन्तु भगवत्पादैः यद् रूपकं प्रदत्तं तस्मिन् रूपके सूर्यः एव स्वीकर्तव्यः, चन्द्रमाः न स्वीकर्तव्यः। तस्य इदमेकं प्रयोजनं यद् आत्मनः रूपकत्वेन सर्वत्र सूर्यस्यैव चर्चा कृता वर्तते। सूर्यः जगतः आत्मा, तद्वद् अस्माकं शरीरे अपि एकः आत्मा अस्ति। आत्मनः तुलना सूर्येण सह भवति, सूर्यस्य तुलना आत्मना सह भवति। मनसः तुलना चन्द्रमसा सह भवति, चन्द्रमसः तुलना मनसा सह भवति। अतः मनसः कारकः चन्द्रमाः अस्ति वा चन्द्रमाः मनसः कारकः अस्ति। आत्मनः कारकः सूर्यः अस्ति। आत्मा त्वं गिरिजामति सहचरा प्राणा शरीरं गृहम्। तर्हि अत्र आत्मा इति शब्देन भगवान् शङ्करः भगवत्पादैः एव स्वीकृतः वर्तते मानसपूजायाम्। अत्र आत्मा एतस्मिन् श्लोके आत्मा इत्यस्य कः अर्थः? आत्मा इत्यस्य अर्थः अस्ति शङ्करः। गिरिजामतिः, मतिः अर्थात् शिवा, शिवः नाम आत्मा, मतिः नाम शिवा। श्लोके भगवत्पादानामेव वचनम्। उपनिषत्सु अपि बहुधा अयम् आगच्छति प्रसङ्गः। यत्र यत्र आत्मनः वर्णनमस्ति तत्र तत्र सूर्यस्य कल्पना कृता वर्तते, तत्र तत्र सूर्यस्य रूपकं दत्तमस्ति। यथा जगत् प्रकाशितं सूर्येण भवति तद्वत् इदं शरीरमपि प्रकाशितं भवति आत्मनः सूर्येण वा आत्मनः प्रकाशेन इति कृत्वा इदं शरीरं नाम घटः। गुर्जर भाषायां बहूनि काव्यानि भजनानि च तादृशानि सन्ति यत्र घट अर्थात् शरीरम् इति स्पष्टं सिद्धं च कृतमस्ति। मम शरीर घटे वा मम घटे विराजितः अस्ति श्रीनाथ प्रभुः इति एकं प्रसिद्धं गीतम्।
तर्हि अत्र घटः जलं प्रतिबिम्बम्, घटः जलं प्रतिबिम्बम्, घटः शरीरं जलं विचाराः प्रतिबिम्बं जीवः। एवं प्रकारेण यदि अस्माभिः अवलोक्यते, सूक्ष्म चिन्तनं च क्रियते चेत् ज्ञातुं शक्यते अत्र भगवत्पादैः इदमेव रूपकं किमर्थं प्रदत्तमिति। नान्यथा सरोवरे अपि भवति, किं भवति? जलं। समुद्रेऽपि भवति जलं, कूपे अपि भवति जलं, किन्तु अत्र घटः एव स्वीकृतः। कारणं स च घटः एतस्य शरीरस्य रूपकभूतः अस्ति, एतस्य शरीरस्य प्रतिनिधित्वं करोति, शरीरम् अभिभ्यनक्ति इति कृत्वा सः घटः। घटे जलमस्ति, जलमस्ति नाम जलानि सन्ति। वास्तविक रूपेण यदि स्वीकर्तव्यमस्ति चेत् जलं नास्ति, जलानि सन्ति। जलं जले जलानि, नपुंसकलिङ्गे जलशब्दस्य रूपाणि भवन्ति, अर्थात् अधिकं जलमस्ति। तद्वद् अस्माकं मस्तिष्केऽपि बहवः अधिकाः विचाराः सन्ति इति कृत्वा तत् जलम्। एवं च यत् प्रतिबिम्बम्, इदं प्रतिबिम्बं नास्ति, अपि तु अयमेव सूर्यः अस्ति। तद्वत् मम घटे यत् जले, तस्मिन् जले प्रतिबिम्ब रूपेण अहं यत् पश्यामि तत् प्रतिबिम्बं नास्ति, अपि तु सूर्यः अस्ति। अर्थात् अयं जीवः एव आत्मा अस्ति इति जीवात्मनः अत्र कल्पना कृता वर्तते। जीवभावः, जीवभावः यावद् आत्मज्ञानं न भवति तावत् कालपर्यन्तं जीवः एव आत्मा अस्ति इति वयं वदामः। किन्तु मायायाः आवरणं यदा निर्गच्छति, यदा प्रतिबिम्बं मिथ्या अस्ति, वास्तविक रूपेण प्रकाशितः सूर्यः नभोमण्डले अस्ति, तद्वद् वास्तविक रूपेण एतस्य घटस्य प्रकाशकः आत्मा भिन्नः अस्ति, जीवः भिन्नः अस्ति इति ज्ञानं यदा भवति तदानीं सः विद्वान् अस्ति, तदानीम् अयं विषयः सिद्धः भवति। एवं च भगवत्पादाः यद् वर्णयन्ति यत् कोऽयमात्मा, एतद् रूपम् अत्र सिद्धं भवति। कोऽयमात्मा इति रूपं सिद्धं भवति। तर्हि अस्माभिः अनेन रूपकेण इदम् एतत् स्वीकर्तव्यमासीत् यत् इदमेव परं सत्यमस्ति। भगवत्पादाः कथयन्ति, किं कथयन्ति? स्वयं प्रकाशो विदुषा यथा तथा। अत्र श्लोके विदुषा इति तृतीय एकवचनं स्वीकृतं वर्तते, विद्वान् इत्यत्र विदुषा। तर्हि पंडितेन, ज्ञानिना, महापुरुषेण इदमेकं ज्ञेयमस्ति, यथा सूर्यः स्वयं प्रकाशितः अस्ति तद्वदयम् आत्मा अपि स्वयं प्रकाशितः अस्ति। कस्यचित् आवश्यकता नास्ति, कस्यचित् तत्र साहाय्यम् अपेक्षितं नास्ति। शरीरं तावत् कालपर्यन्तम् एव प्रकाशितमस्ति यावत् कालपर्यन्तम् एतस्मिन् शरीरे आत्मा अस्ति। एकवारं शरीरात् आत्मा निर्गच्छति, पश्चात् एतत् शरीरं कीदृशं मलिनम् एवं च कृष्णवर्णीयं भवति तद्वयं न जानीमः। कारणं प्रकाशकः आत्मा निर्गतः इति कृत्वा अयं घटः भग्नः। पश्चात् घटस्य किमपि मूल्यं नास्ति, पश्चात् शरीरस्य किमपि मूल्यं नास्ति यावत् कालपर्यन्तं। तर्हि इदमत्र एकं स्पष्टं भवति, यदि आत्मना एतत् सर्वम् इदं शरीरं प्रकाशितम् अस्ति चेत् यस्य प्रकाशेन शरीरं प्रकाशितम् अस्ति तस्य सूर्यस्य अस्माभिः आराधना उपासना वा कर्तव्या भवति। अर्थात् आत्मा सेवनीयः, आत्मा श्रोतव्यः, आत्मा द्रष्टव्यः, आत्मा मंतव्यः, आत्मा निधिध्यासितव्यः इति स्पष्टं भवति। आत्मा वा अरे द्रष्टव्यः, श्रोतव्यः, मंतव्यः, निधिध्यासितव्यः, एतद् यदुक्तम् अस्ति तदत्र स्पष्टं भवति। अस्माभिः घटस्यापि आराधना न कर्तव्या अस्ति, जलमपि न द्रष्टव्यमस्ति, प्रतिबिम्बमपि न मंतव्यं न मननीयमस्ति, अपितु आत्मा निधिध्यासितव्यः अस्ति। वास्तविक रूपेण यस्य प्रकाशः अस्ति सः प्रकाशः एव अस्माभिः सेवनीयः, श्रोतव्यः, मंतव्यः, निधिध्यासितव्यः, आस्वादनीयः। इदम् अत्र उक्तम्। एवं च एतत् स्पष्टतया यः जानाति स एव विद्वान्। विद्वान् जानाति, स्वयं प्रकाशितः आत्मा, स्वयं प्रकाशितः अस्ति, सूर्यः स्वयं प्रकाशितः अस्ति।
इति विद्वान् जानाति। एवं च नियमः अस्ति, विद्वान् एव विजानाति विद्वज्जन परिश्रमम्। भगवत्पादैः अयं श्लोकः अयं भावः केन प्रकारेण अवतरितः तत्तु कश्चित् विद्वान् एव जानाति। विदुषां परिश्रमः ये विद्वांसः भवन्ति ते एव जानन्ति, सर्वेषां समेषां सामर्थ्यं नास्ति तत्र। तर्हि अत्र इदम् अस्माभिः स्वीकर्तव्यमस्ति यद् एतस्मिन् श्लोके रूपकत्वेन भगवत्पादैः यद् वर्णितं तत्र घटः नाम शरीरमस्ति, जलं नाम विचाराः सन्ति, कल्पनाः सन्ति, इच्छाः सन्ति, यत् किमपि ग्रहीतुं शक्यते। एवं च प्रतिबिम्बं नाम जीवः अस्ति। यथा प्रतिबिम्बं मिथ्या अस्ति वा प्रतिबिम्बम् एव सूर्यः नास्ति तद्वत् जीवः अस्ति, आत्मा नास्ति इति अत्र स्पष्टं भवति। पुनरेकवारम् अहं श्लोकं तत् स्पष्टं करोमि। घटं जलं तद्गतमर्कबिम्बं, गतम् अर्कबिम्बं, घटं जलं तद्गतमर्कबिम्बं विहाय सर्वं विनिरीक्ष्यतेऽर्कः। एतत् सर्वं विहाय नाम घटोऽपि नास्ति, जलमपि नास्ति, प्रतिबिम्बमपि नास्ति चेद् अपि विनिरीक्ष्यते। अत्र वि नि इति उपसर्गद्वयपूर्वकम् ईक्षणे धातुः वर्तते, तस्य आत्मनेपद प्रयोगः अत्र कृतः अस्ति। विनिरीक्ष्यते अर्कः, अर्कः नाम सूर्यः। घटं नास्ति चेदपि सूर्यः अस्ति, तद्वत् शरीरं नास्ति चेदपि आत्मा अस्ति, किन्तु आत्मा नास्ति चेदपि शरीरमस्ति इति वक्तुं न शक्यते। शरीरं विना आत्मा स्थातुं शक्नोति, किन्तु आत्मानं विना शरीरं स्थातुं न शक्नोति। शक्नोति किन्तु दीर्घकालं यावत् स्थातुं न शक्नोति। यावत् कालपर्यन्तम् आत्मा शरीरं विना तिष्ठति तावत् कालपर्यन्तं शरीरम् आत्मानं विना स्थातुं न शक्नोति इति कथनस्य बीजं, कथनस्य तात्पर्यम्। तटस्थ एतत्त्रितयावभासकः स्वयं प्रकाशो विदुषा यथा तथा। एवं प्रकारेण उक्तम्। अत्र स्वयं प्रकाशः, कारणं सूर्यः स्वयं प्रकाशितः अस्ति, तद्वदयम् आत्मापि स्वयं प्रकाशितः वर्तते। इतोपि अयं विषयः अग्रे भगवत्पादाः पुनः सिद्धं कुर्वन्ति, किन्तु श्लोकत्रितयं वर्तते। श्लोकत्रितयं त्रयाणां श्लोकानाम् एकः गुच्छः अस्ति इति कृत्वा कस्यचित् नूतनस्य विषयस्य प्रारम्भः वयं पुनः कालक्रमेण विधास्यामः, करिष्यामः। अद्य एतावदलं पुनः भगवता एवं च भगवत्पादैः अयम् अवसरः प्रदत्तः। एतस्मिन् समयेऽपि भवन्तः समुपस्थिताः इति कृत्वा वयं सर्वेपि परमात्मनः ऋणिनः स्मः। भवतः सर्वान् प्रति कार्तज्ञभावं विनिवेद्य द्वाभ्यां श्लोकाभ्यां पुनरेकवारमिदं ऋषिपञ्चम्याः ऋषिसत्रं ऋषिचरणयोः समर्प्य अस्माभिः एतत् पूर्णं कर्तव्यम्। अद्य महत्त्वपूर्णः दिवसः। महत्त्वपूर्णः दिवसः नाम ऋषिऋणात् मुक्त्यै एकः कश्चिद् नियमः अद्य स्वीकर्तव्यः भवति वा एकं किमपि व्रतं स्वीकर्तव्यं भवति। अद्य यथा कथमपि इदं सत्रम् अस्माभिः स्वीकर्तव्यमासीत्, तस्य एकमेव कारणमासीत् यत् ऋषीणां ऋणम् अस्मासु वर्तते, तस्मात् ऋणात् मुक्त्यै एकः कश्चिदयं नम्रः प्रयासः भवति चेदपि ऋषिभ्यः अयम् अर्घ्यः भविष्यति इति धिया अस्माभिः विलम्बेनापि इदं सत्रं चालितं। भवन्तः समुपस्थिताः, इदमस्ति भवतां सर्वेषाम् औदार्यं। पुनरेकवारं भगवच्चरणयोः प्रणामान् विधाय श्लोकाभ्यां सत्रमिदमहं समर्पयामि। ऋषिवन्दनां च कृत्वा एतत् पूर्णं करोमि। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।